लीलालब्धस्थापितलुप्ताखिललोकान् लोकातीतैर्योगिभिरन्त शिरमृग्यां बालादित्यश्रेणिसमान द्युतिपुञ्जां गौरीमम्बाम्बुरुहाक्षि अहमीडे गौरीमम्बाम्बुरुहाक्षि अहमीडे प्रत्याहारध्यानसमाधे स्थितिभाजां नित्यं चित्ते निर्वृतिकाष्ठां कलयन्तीं सत्यज्ञानानन्दमयीं तां तनुरूपां गौरीमम्बाम्बुरुहाक्षि अहमीडे गौरीमम्बाम्बुरुहाक्षि अहमीडे चन्द्रापीडानन्दितमन्दस्मितवक्त्रां चन्द्रापीडालङ्कृतनीलालकभाराम् इन्द्रोपेन्द्रदर्चितपादाम्बुजयुग्मां गौरीमम्बाम्बुरुहाक्षि अहमीडे गौरीमम्बाम्बुरुहाक्षि अहमीडे आदिक्षान्तमक्षरमूर्त्या विलसन्तीं भूते भूते भूतकदम्बप्रसवित्रीं शब्दब्रह्मानन्दमयीं तां तटिदाभां गौरीमम्बाम्बुरुहाक्षि अहमीडे गौरीमम्बाम्बुरुहाक्षि अहमीडे मूलाधारदुत्थितमिवीथ्या विधिरन्ध्रं सौरं चान्द्रं व्याप्य विहार ज्वलिताङ्गीं येयं सूक्ष्मात् सूक्ष्मतनुस्तां सुखरूपां गौरीमम्बाम्बुरुहाक्षि अहमीडे गौरीमम्बाम्बुरुहाक्षि अहमीडे नित्यशुद्धो निष्फल एको जगदीशः साक्षी यस्याः सर्गविधौ संहरणे च विश्वत्राणक्रीडनलोलां शिवपत्नीं गौरीमम्बाम्बुरुहाक्षि अहमीडे गौरीमम्बाम्बुरुहाक्षि अहमीडे यस्याः कुक्षौ लीनमखण्डं जगदण्डं भूयो भूयः प्रादुरभूदुत्थितमेव पत्या सार्धं ताम्रजटाद्रौ विहरन्तीं गौरीमम्बाम्बुरुहाक्षि अहमीडे गौरीमम्बाम्बुरुहाक्षि अहमीडे यस्यामोतं प्रोतमशेषं मणिमाला सूत्रे यद्वत् क्वापि चरं चाप्यचरं च तामध्यात्मज्ञानपदव्यागमनीयां गौरीमम्बाम्बुरुहाक्षि अहमीडे गौरीमम्बाम्बुरुहाक्षि अहमीडे नानाकारैः शक्तिकदम्बैर्भुवनानि
व्याप्य स्वैरं क्रीडति येयं स्वयमेका कल्याणीं तां कल्पलतामानति भाजां गौरीमम्बाम्बुरुहाक्षि अहमीडे गौरीमम्बाम्बुरुहाक्षि अहमीडे आशापाशक्लेशविनाशं विदधानां पादाम्भोजध्यानपराणां पुरुषाणाम् ईशामीशार्धाङ्गहरां तामभिरामां गौरीमम्बाम्बुरुहाक्षि अहमीडे गौरीमम्बाम्बुरुहाक्षि अहमीडे प्रातः काले भावविशुद्धः प्रणिधानात् भक्त्या नित्यं जल्पति गौरी दशकं यः वाचां सिद्धिं सम्पदमग्र्यां शिवभक्तिं तस्यावश्यं पर्वतपुत्री विदधाति तस्यावश्यं पर्वतपुत्री विदधाति इति श्रीमच्छङ्कर इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पादपूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीगौरीदशकं सम्पूर्णं सन्मङ्गलानि भवन्तु।